सप्तषष्टितमः सर्गः। ते निवृत्ता महाकायाः श्रुत्वाङ्गदवचस्तदा नैष्ठिकीम् बुद्धिमास्थाय सर्वे सङ्ग्रामकाङ्क्षिणः समुदीरितवीर्यास्ते समारोपितविक्रमाः पर्यवस्थापिता वाक्यैरङ्गदेन बलीयसा प्रयाताश्च गता हर्षम् मरणे कृतनिश्चयाः चक्रुः सुतुमुलम् युद्धम् वानरास्त्यक्तजीविताः अथ वृक्षान्महाकायाः सानूनि सुमहान्ति च वानरास्तूर्णमुद्यम्य कुम्भकर्णमभिद्रवन् कुम्भकर्णः सुसङ्क्रुद्धो गदामुद्यम्य वीर्यवान् धर्षयन् स महाकायः समन्ताद्यक्षिपद्रिपून् शतानि सप्त चाष्टौ च सहस्राणि च वानराः प्रकीर्णाश्येरते भूमौ कुम्भकर्णेन ताडिताः षोडशाष्टौ च दश च विंशत्त्रिंशत् तथैव च परिक्षिप्य च बाहुभ्याम् खादन् स परिधावति भक्षयन् भृशसङ्क्रुद्धो गरुडः पन्नगानिव कृच्छ्रेण च समाश्वस्ताः सङ्गम्य च ततस्ततः वृक्षाद्रिहस्ता हरयस्तस्थुः सङ्ग्राममूर्धनि ततः पर्वतमुत्पाट्य द्विविधः प्लवगर्षभः दुद्रावगिरिशृङ्गाभम् विलम्ब इवतो यदः तम् समुत्पाट्य चिक्षेप कुम्भकर्णाय वानरः तमप्राप्य महाकायम् तस्य सैन्ये पतत्ततः ममर्दाश्वान् गजांश्चापि रथांश्चापि गजोत्तमान् तानि चान्यानि रक्षांसि एवम् चान्यद्गिरेः शिरः तच्छैलवेगाभिहतम् हताश्वम् हतसारथिम् रक्षसाम् रुधिरक्लिन्नम् बभूवायोधनम् महत् रथिनो वानरेन्द्राणाम् शरैः कालान्तकोपमैः शिरांसि नर्दताम् जह्रुः सहसा भीमनिस्वनाः वानराश्च महात्मानः समुत्पाट्य महाद्रुमान् रथानश्वान् गजानुष्ट्रान् राक्षसानभ्यसूदयन् हनूमाञ्छैलशृङ्गाणि शिलाश्च विविधान् द्रुमान् बवर्ष कुम्भकर्णस्य शिरस्यम्बरमास्थितः तानि पर्वतशृङ्गाणि शूलेन स बिभेदः बभञ्ज वृक्षवर्षम् च कुम्भकर्णो महाबलः ततो हरीणाम् तदनीकमुग्रम् दुद्रावशूलम् निशितम् प्रगृह्य तस्थौ सतस्यापततः परस्तान्महीधराग्रम् हनुमान् प्रगृह्य स कुम्भकर्णम् कुपितो जघान वेगेन शैलोत्तमभीमकायम् सञ्चुक्षुभेतेन तदाभिभूतो मेदार्धगात्रो रुधिरावसिक्तः सशूलमाविध्य तडित्प्रकाशम् गिरिम् यथा प्रज्वलिताग्निशृङ्गम् बाह्वन्तरे मारुतिमाजघान गुहोचलम् क्रौञ्चमिवोग्रशक्त्या सशूलनिर्भिन्न महाभुजान्तरः प्रविह्वलः शोणितमुद्वमन्मुखात् ननाद भीमम् हनुमान् महाहवे युगान्तमेघस्तनितस्वनोपमम् ततो विनेदुः सहसा प्रहृष्टा रक्षो गणास्तम् व्यथितम् समीक्ष्य प्लवङ्गमास्तु व्यथिता भयार्ताः प्रदुद्रुवुः संयति कुम्भकर्णात् ततस्तु नीलो बलवान् पर्यवस्थापयन् बलम् प्रविचिक्षेप शैलाग्रम् कुम्भकर्णाय धीमते तदा पतन्तम् सम्प्रेक्ष्य मुष्टिनाभिजघानः मुष्टिप्रहाराभिहतम् तच्छैलाग्रम् व्यशीर्यत सविस्फुलिङ्गम् सज्ज्वालम् निपपातमहीतले ऋषभः शरभो नीलो गवाक्षो गन्धमादनः पञ्चवानरशार्दूलाः कुम्भकर्णमुपाद्रवन् शैलैर्वृक्षैस्तलैः पादैर्मुष्टिभिश्च महाबलाः कुम्भकर्णम् महाकायम् निजघ्नुः सर्वतो युधि स्पर्शानिव प्रहारांस्तान् वेदयानो न विव्यथे ऋषभम् तु महावेगम् बाहुभ्याम् परिषस्वजे कुम्भकर्णभुजाभ्याम् तु पीडितो वानरऋषभः निपपातऋषभो भीमः प्रमुखागतशोणितः मुष्टिना शरभम् हत्वा जानुना नीलमाहवे
आजघानगवाक्षम् तु तलेनेन्द्ररिपुस्तदा पादेनाभ्यहनत्क्रुद्धस्तरसा गन्धमादनम् दत्तप्रहारव्यथिता मुमुहुः शोणितोक्षिताः निपेतुस्ते तु मेदिन्याम् निकृत्ता इव किम् शुकाः तेषु वानरमुख्येषु पातितेषु महात्मसु वानराणाम् सहस्राणि कुम्भकर्णम् प्रदुद्रुवुः तम् शैलमिव शैलाभाः सर्वे तु प्लवगर्षभाः समारुह्य समुत्पत्य ददंशुश्च महाबलाः तन्नखैर्दशनैश्चापि मुष्टिभिर्बाहुभिस्तथा कुम्भकर्णम् महाबाहुम् निजघ्नुः प्लवगर्षभाः स वानरसहस्रैस्तु विचितः पर्वतोपमः रराजराक्षसव्याघ्रो गिरिरात्मरुहैरिव बाहुभ्याम् वानरान् सर्वान् प्रगृह्य स महाबलः भक्षयामास सङ्क्रुद्धो गरुडः पन्नगानिव प्रक्षिप्ताः कुम्भकर्णेन वक्त्रे पातालसन्निभे नासापुटाभ्याम् सञ्जग्मुः कर्णाभ्याम् चैव वानराः भक्षयन् भृशसङ्क्रुद्धो हरीन् पर्वतसन्निभः बभञ्ज वानरान् सर्वान् सङ्क्रुद्धो राक्षसोत्तमः मांसशोणितसङ्क्लेदाम् कुर्वन् भूमिम् स राक्षसः चचार हरिसैन्येषु कालाग्निरिव मूर्च्छितः वज्रहस्तो यथा शक्तः पाशहस्त इवान्तकः शूलहस्तो बभौ युद्धे कुम्भकर्णो महाबलः यथा शुष्कान्यरण्यानि ग्रीष्मे दहति पावकः तथा वानरसैन्यानि कुम्भकर्णो ददाहसः ततस्ते वध्यमानास्तु हतयूथाः प्लवङ्गमाः वानराभयसंविघ्ना विनेदुर्विकृतैः स्वरैः अनेकशो वध्यमानाः कुम्भकर्णेन वानराः राघवम् शरणम् जग्मुर्व्यथिता भिन्नचेतसः प्रभग्नान् वानरान् दृष्ट्वा वज्रहस्तात्मजात्मजः अभ्यधावत वेगेन कुम्भकर्णम् महाहवे शैलशृङ्गम् महद्गृह्य विनदन् स मुहुर्मुहुः त्रासयन् राक्षसान् सर्वान् कुम्भकर्णपदानुगान् चिक्षेप शैलशिखरम् कुम्भकर्णस्य मूर्धनि स तेनाभिहतो मूर्ध्नि शैलेनेन्द्ररिपुस्तदा कुम्भकर्णः प्रजज्वाल क्रोधेन महता तदा सोऽभ्यधावत वेगेन वालिपुत्रममर्षणः कुम्भकर्णो महानादस्त्रासयन् सर्ववानरान् शूलम् ससर्ज वैरोषादङ्गदेतु महाबलः तदा पतन्तम् बलवान् युद्धमार्गविशारदः लाघवान् मोक्षयामास बलवान् वानरर्षभः उत्पत्य चैनम् तरसा तलेनोरस्य ताडयत् स तेनाभिहतः कोपात् प्रमुमोहाचलोपमः सलब्धसंज्ञोतिबलो मुष्टिम् सङ्गृह्य राक्षसः अपहस्तेन चिक्षेप विसञ्ज्ञः स पपातः तस्मिन् प्लवगशार्दूले विसञ्ज्ञे पतिते भुवि तच्छूलम् समुपादाय सुग्रीवमभिदुद्रुवे तमापतन्तम् सम्प्रेक्ष्य कुम्भकर्णम् महाबलम् उत्पपात तदा वीरः सुग्रीवो वानराधिपः स पर्वताग्रमुत्क्षिप्य समाविध्य महाकपिः अभिदुद्राव वेगेन कुम्भकर्णम् महाबलम् तमापतन्तम् सम्प्रेक्ष्य कुम्भकर्णः प्लवङ्गमम् तस्थौ विवृत्त सर्वाङ्गो वानरेन्द्रस्य सम्मुखः कपिशोणितदिग्धाङ्गम् भक्षयन्तम् महाकपीन् कुम्भकर्णम् स्थितम् दृष्ट्वा सुग्रीवो वाक्यमब्रवीत् पातिताश्च त्वया वीराः कृतम् कर्म सुदुष्करम् भक्षितानि च सैन्यानि प्राप्तम् ते परमम् यशः त्यज तद्वानरानीकम् प्राकृतैः किम् करिष्यसि सहस्वैकम् निपातम् मे पर्वतस्यास्य राक्षस तद्वाक्यम् हरिराजस्य सत्त्वधैर्यसमन्वितम् श्रुत्वा राक्षसशार्दूलः कुम्भकर्णोऽब्रवीद्वचः प्रजापतेस्तु पौत्रस्त्वम् तथैवर्क्षरजः सुतः धृतिपौरुषसम्पन्नस्तस्माद्गर्जसि वानरा स कुम्भकर्णस्य वचो निशम्य व्याविध्य शैलम् सहसा मुमोच
तेनाजघानोरसि कुम्भकर्णम् शैलेन वज्राशनि सन्निभेन तच्छैलशृङ्गम् सहसा विभिन्नम् भुजान्तरे तस्य तदा विशाले ततो विषेदुः सहसा प्लवङ्गा रक्षो गणाश्चापि मुदा विनेदुः स शैलशृङ्गाभिहतश्चुकोपननादरोषाच्च विवृत्य वक्त्रम् व्याविध्यशूलम् सतडित्प्रकाशम् चिक्षेपहर्यृक्षपतेर्वधाय तत्कुम्भकर्णस्य भुजप्रणुन्नम् शूलम् शितम् काञ्चन दामयष्टिम् क्षिप्रम् समुत्पत्य निगृह्य दोर्भ्याम् बभञ्ज वेगेन सुतोऽनिलस्य कृतम् भारसहस्रस्य शूलम् कालाय सम्महत् बभञ्जजानुमारोप्य तदा हृष्टः प्लवङ्गमः शूलम् भग्नम् हनुमता दृष्ट्वा वानरवाहिनी हृष्टाननाद बहुशः सर्वतश्चापि दुद्रुवे बभूवाथ परित्रस्तो राक्षसो विमुखोऽभवत् सिंहनादम् च ते चक्रुः प्रहृष्टा वनगोचराः मारुतिम् पूजयाञ्चक्रुर्दृष्ट्वा शूलम् तथा गतम् स तत्तथा भग्नमवेक्ष्य शूलम् चुकोपरक्षोऽधिपतिर्महात्मा उत्पाट्य लङ्कामलयात् सशृङ्गम् जघान सुग्रीवमुपेत्य तेन स शैलशृङ्गाभिहतो विसञ्ज्ञः पपात भूमौ युधि वानरेन्द्रः तम् वीक्ष्य भूमौ पतितम् विसञ्ज्ञम् नेदुः प्रहृष्टा युधि यातुधानाः समभ्युपेत्याद्भुतघोरवीर्यम् स कुम्भकर्णो युधि वानरेन्द्रम् जहार सुग्रीवमभिप्रगह्य यथानिलो मेघमिव प्रचण्डः स तम् महामेघनिकाशरूपमुत्पाट्य गच्छन् युधि कुम्भकर्णः रराजमेरुप्रतिमानरूपो मेरुर्यथा व्युच्छ्रितघोरशृङ्गः ततस्तमादाय जगाम वीरः संस्तूयमानो युधि राक्षसेन्द्रः शृण्वन्निनादम् त्रिदिवालयानाम् प्लवङ्गराजग्रह विस्मितानाम् ततस्तमादाय तदा समेने हरीन्द्रमिन्द्रोपममिन्द्रवीर्यः अस्मिन् हते सर्वमिदम् हतम् स्यात् स राघवम् सैन्यमितीन्द्रशत्रुः विद्रुताम् वाहिनीम् दृष्ट्वा वानराणामितस्ततः कुम्भकर्णेन सुग्रीवम् गृहीतम् चापि वानरम् हनूमांश्चिन्तयामास मतिमान् मारुतात्मजः एवम् गृहीते सुग्रीवे किम् कर्तव्यम् मया भवेत् यद्धिन्याय्यम् मया कर्तुम् तत्करिष्याम्यसंशयम् भूत्वा पर्वतसङ्काशो नाशयिष्यामि राक्षसम् मया हते संयति कुम्भकर्णे महाबले मुष्टिविशीर्णदेहे विमोचिते वानरपार्थिवे च भवन्तु हृष्टाः प्लवगाः समग्राः अथवा स्वयमप्येष मोक्षम् प्राप्स्यति वानरः गृहीतोऽयम् यदि भवेत् त्रिदशैः सासुरोरगैः मन्येन तावदात्मानम् बुध्यते वानराधिपः शैलप्रहाराभिहतः कुम्भकर्णेन संयुगे अयम् मुहूर्तात् सुग्रीवो लब्धसंज्ञो महाहवे आत्मनो वानराणाम् च यत्पथ्यम् तत्करिष्यति मया तु मोक्षितस्यास्य सुग्रीवस्य महात्मनः अप्रीतिश्च भवेत् कष्टा कीर्तिनाशश्च शाश्वतः तस्मान्मुहूर्तम् काङ्क्षिष्ये विक्रमम् मोक्षितस्य तु भिन्नम् च वानरानीकम् तावदाश्वासयाम्यहम् इत्येवम् चिन्तयित्वा च हनूमान् मारुतात्मजः भूयः संस्तम्भयामास वानराणाम् महाचमूम् स कुम्भकर्णोऽथ विवेश लङ्काम् स्फुरन्तमादाय महाहरिम् तम् विमानचर्यागृहगोपुरस्थैः पुष्पाग्र्यवर्षैरभिपूज्यमानः लाजगन्धोदवर्षैस्तु सेच्यमानः शनैः शनैः राजवीथ्यास्तु शीतत्वात् संज्ञाम् प्राप महाबलः ततश्च संज्ञामुपलभ्य कृच्छ्राद्बलीयसस्तस्य भुजान्तरस्थः अवेक्षमाणः पुरराजमार्गम् विचिन्तयामास मुहुर्महात्मा एवम् गृहीतेन कथम् नु नाम शक्यम् मया सम्प्रति कर्तुमद्य
तथा करिष्यामि यथा हरीणाम् भविष्यतीष्टम् च हितम् च कार्यम् ततः कराग्रैः सहसा समेत्य राजा हरीणाममरेन्द्रशत्रोः खरैश्च कर्णौ दशनैश्च नासाम् ददंशपादैर्विददार पार्श्वौ स कुम्भकर्णो हृतकर्णनासो विदारितस्तेन रदैर्नखैश्च रोषाभिभूतः क्षतजार्द्रगात्रः सुग्रीवमाविध्य पिपेष भूमौ स भूतले भीमबलाभिपिष्टः सुरारिभिस्तैरभिहन्यमानः जगामखम् कन्दुकवज्जवेन पुनश्च रामेण समाजगाम कर्णनासाविहीनस्तु कुम्भकर्णो महाबलः राजशोणितोत्सिक्तो गिरिः प्रस्रवणैरिव शोणितार्द्रो महाकायो राक्षसो भीमदर्शनः युद्धायाभिमुखो भूयो मनश्चक्रे निशाचरः अमर्षाच्छोणितोद्गारी शुशुभे रावणानुजः नीलाञ्जनचयप्रख्यः ससन्ध्य इवतो यदः गते च तस्मिन् सुरराजशत्रुः क्रोधात् प्रदुद्रावरणाय भूयः अनायुधोऽस्मीति विचिन्त्य रौद्रो घोरम् तदा मुद्गरमाससाद ततः स पुर्याः सहसा महौजा निष्क्रम्य तद्वानरसैन्यमुग्रम् बभक्षरक्षो युधि कुम्भकर्णः प्रजायुगान्ताग्निरिव प्रवृद्धः बुभुक्षितः शोणितमांसगृध्नुः प्रविश्य तद्वानरसैन्यमुग्रम् चखादरक्षांसि हरीन् पिशाचान् रक्षांश्च मोहान् युधि कुम्भकर्णः यथैव मृत्युर्हरते युगान्ते स भक्षयामास हरींश्च मुख्यान् एकम् द्वौ त्रीन् बहून् क्रुद्धो वानरान् सह राक्षसैः समादायैकहस्तेन प्रचिक्षेपत्वरन्मुखे सम्प्रस्रवंस्तदा मेदः शोणितम् च महाबलः वध्यमानो नगेन्द्राग्रैर्भक्षयामास वानरान् ते भक्ष्यमाणा हरयो रामम् जग्मुस्तदा गतिम् कुम्भकर्णो भृशम् क्रुद्धः कपीन् खादन् प्रधावति शतानि 7 च 20 तथैव च सम्परिष्वज्य बाहुभ्याम् खादन् विपरिधावति मेदो वसा शोणितदिग्धगात्रः कर्णावसक्तग्रथितान्त्रमालः ववर्षशूलानि सुतीक्ष्णदंष्ट्रः कालो युगान्तस्थ इव प्रवृद्धः तस्मिन् काले सुमित्रायाः पुत्रः परबलार्दनः चकार लक्ष्मणः क्रुद्धो युद्धम् परपुरञ्जयः स कुम्भकर्णस्य शरान् शरीरे 7 वीर्यवान् निचखानाददे चान्यान् विससर्ज च लक्ष्मणः पीड्यमानस्तदस्त्रम् तु विशेषम् तत्स राक्षसः ततश्चुकोपबलवान् सुमित्रानन्दवर्धनः अथास्य कवचम् शुभ्रम् जाम्बूनदमयम् शुभम् प्रच्छादयामास शरैः सन्ध्याभ्रमिव मारुतः नीलाञ्जनचयप्रख्यः शरैः काञ्चनभूषणैः आपीड्यमानः शुशुभे मेघैः सूर्य इवांशुमान् ततः स राक्षसो भीमः सुमित्रानन्दवर्धनम् सावज्ञमेव प्रोवाच वाक्यम् मेघौघनिस्वनः अन्तकस्याप्यकष्टेन युधि जेतारमाहवे युध्यता मामभीतेन ख्यापिता वीरता त्वया प्रगृहीता युधस्येह मृत्योरिव महामृधे तिष्ठन्नप्यग्रतः पूज्यः किमु युद्धप्रदायकः ऐरावतम् समारूढो वृतः सर्वामरैः प्रभुः नैव शक्रोऽपि समरे स्थितपूर्वः कदाचन अद्य त्वयाहम् सौमित्रे बालेनापि पराक्रमैः तोषितो गन्तुमिच्छामि त्वामनुज्ञाप्य राघवम् यत्तु वीर्यबलोत्साहैस्तोषितोऽहम् रणे त्वया राममेवैकमिच्छामि हन्तुम् यस्मिन् हते हतम् रामे मयात्र निहते येऽन्ये स्थास्यन्ति संयुगे तानहम् योधयिष्यामि स्वबलेन प्रमाथिना इत्युक्तवाक्यम् तद्रक्षः प्रोवाच स्तुतिसंहितम् मृधे घोरतरम् वाक्यम् सौमित्रिः प्रहसन्निव
यस्त्वम् शक्रादिभिर्देवैरसह्यः प्राप्य पौरुषम् तत्सत्यम् नान्यथा वीरदृष्टस्तेऽद्य पराक्रमः एष दाशरथी रामस्तिष्ठत्यद्रिरिवाचलः इति श्रुत्वा ह्यनादृत्य लक्ष्मणम् स निशाचरः अतिक्रम्य च सौमित्रिम् कुम्भकर्णो महाबलः राममेवाभिदुद्राव कम्पयन्निव मेदिनीम् अथ दाशरथी रामो रौद्रमस्त्रम् प्रयोजयन् कुम्भकर्णस्य हृदये ससर्ज निशिताञ्छरान् तस्य रामेण विद्धस्य सहसाभिप्रधावतः अङ्गारमिश्राः क्रुद्धस्य मुखान्निश्चेरुरर्चिषः रामास्त्रविद्धो घोरम् वैनर्दम् राक्षसपुङ्गवः अभ्यधावत संक्रुद्धो हरीन् विद्रावयन् रणे तस्योरसि निमग्नास्ते शराबर्हिणवाससः हस्ताच्चास्य परिभ्रष्टा गदा चोर्व्याम् पपातः आयुधानि च सर्वाणि विप्रकीर्यन्त भूतले स निरायुधमात्मानम् यदा मेने महाबलः मुष्टिभ्याम् च कराभ्याम् च चकारकदनम् महत् स बाणैरतिविद्धाङ्गः क्षतजेन समुक्षितः रुधिरम् परिसुस्राव गिरिः प्रस्रवणम् यथा स तीव्रेण च कोपेन रुधिरेण च मूर्च्छितः वानरान् राक्षसान् वृक्षान् खादन् सपरिधावति अथ शृङ्गम् समाविध्य भीमम् भीमपराक्रमः चिक्षेप राममुद्दिश्य बलवानन्तकोपमः अप्राप्तमन्तरा रामः सप्तभिस्तमजिह्मगैः चिच्छेदगिरिशृङ्गम् तम् पुनः सन्धाय कार्मुकम् ततस्तु रामो धर्मात्मा तस्य शृङ्गम् महत्तदा शरैः काञ्चन चित्राङ्गैश्चिच्छेद भरताग्रजः तन्मेरुशिखराकारम् द्योतमानमिव श्रिया द्वेषते वानराणाम् च पतमानमपातयत् तस्मिन् काले स धर्मात्मा लक्ष्मणो राममब्रवीत् कुम्भकर्णवधे युक्तो योगान् परिमृशन् बहून् नैवायम् वानरान् राजन्न विजानाति राक्षसान् मत्तः शोणितगन्धेन स्वान् परांश्चैव खादति साध्वेन मधिरोहन्तु सर्वतो वानरऋषभाः यूथपाश्च यथा मुख्यास्तिष्ठन्त्वस्मिन् समन्ततः अद्यायम् दुर्मतिः काले गुरुभारप्रपीडितः प्रचरन् राक्षसो भूमौ नान्यान् हन्यात् प्लवङ्गमान् तस्य तद्वचनम् श्रुत्वा राजपुत्रस्य भीमतः ते समारुरुहुर्हृष्टाः कुम्भकर्णम् महाबलाः कुम्भकर्णस्तु सङ्क्रुद्धः समारूढः प्लवङ्गमैः व्यधूनयत्तान् वेगेन दुष्टहस्तीव हस्तिपान् तान् दृष्ट्वा निर्धुतान् रामो रुष्टोऽयमिति राक्षसम् समुत्पपात वेगेन धनुरुत्तममाददे क्रोधरक्ते क्षणो धीरो निर्दहन्निव चक्षुषा राघवो राक्षसम् वेगादभिदुद्राववेगितः यूथपान् हर्षयन् सर्वान् कुम्भकर्णबलार्जितान् स चापमादाय भुजङ्गकल्पम् दृढज्यमुग्रम् तपनीयचित्रम् हरीन् समाश्वास्य समुत्पपात रामो निबद्धोत्तमतूणबाणः स वानरगणैस्तैस्तु वृतः परमदुर्जयैः लक्ष्मणानुचरो वीरः सम्प्रतस्थे महाबलः स ददर्श महात्मानम् किरीटनमरिन्दमम् शोणिताप्लुतरक्ताक्षम् कुम्भकर्णम् महाबलः सर्वान् समभिधावन्तम् यथारुष्टम् दिशागजम् मार्गमाणम् हरीन् क्रुद्धम् राक्षसैः परिवारितम् विन्ध्यमन्दरसङ्काशम् काञ्चनाङ्गदभूषणम् स्रवन्तम् रुधिरम् वक्त्राद्वर्षमेघमिवोत्थितम् जिह्वया परिलिह्यन्तम् सृक्किणीशोणितोक्षिते मृद्गन्तम् वानरानीकम् कालान्तकयमोपमम् तम् दृष्ट्वा राक्षसश्रेष्ठम् प्रदीप्तानलवर्चसम् विस्फारयामास तदा कार्मुकम् पुरुषर्षभः स तस्य चापनिर्घोषात् कुपितो राक्षसर्षभः अमृष्यमाणस्तम् घोषमभिदुद्राव राघवम्
ततस्तु वातोद्धतमेघकल्पम् भुजङ्गराजोत्तमभोगबाहुः तमापतन्तम् धरणीधराभमुवाच रामो युधि कुम्भकर्णम् आगच्छ रक्षोऽधिपमाविषादमवस्थितोऽहम् प्रगृहीतचापः अवेहि माम् राक्षसवंशनाशनम् यस्त्वम् मुहूर्ताद्भविता विचेताः रामोऽयमिति विज्ञाय जहास विकृतस्वनम् अभ्यधावत सङ्क्रुद्धो हरीन् विद्रावयन् रणे दारयन्निव सर्वेषाम् हृदयानिव नौकसाम् प्रहस्य विकृतम् भीमम् समेघस्तनितोपमम् कुम्भकर्णो महातेजा राघवम् वाक्यमब्रवीत् नाहम् विराधो विज्ञेयो न कबन्धः खरो न च न वाली न च मारीचः कुम्भकर्णः समागतः पश्य मे मुद्गरम् भीमम् सर्वम् कालाय सम्महत् अनेन निर्जिता देवा दानवाश्च पुरा मया विकर्णनास इति माम् नावज्ञातुम् त्वमर्हसि स्वल्पापि हि न मे पीडा कर्णनासा विनाशनात् दर्शयेक्ष्वाकुशार्दूलवीर्यम् गात्रेषु मे नघा ततस्त्वाम् भक्षयिष्यामि दृष्टपौरुषविक्रमम् स कुम्भकर्णस्य वचो निशम्य रामः स पुङ्खान् विससर्ज बाणान् तैराहतो वज्रसमप्रवेगैर्न चुक्षुभेन व्यथते सुरारिः यैः सायकैः सालवरानि कृत्ता वालीहतो वानरपुङ्गवश्च ते कुम्भकर्णस्य तदा शरीरम् वज्रोपमानव्यथयाम् प्रचक्रुः सवारिधारा इव सायकांस्तान् पिबन् शरीरेण महेन्द्रशत्रुः जघान रामस्य शरप्रवेगम् व्याविध्यतम् मुद्गरमुग्रवेगम् ततस्तु रक्षः क्षतजानुलिप्तम् वित्रासनम् देवमहाचमूनाम् व्याविध्यतम् मुद्गरमुग्रवेगम् विद्रावयामास चमूम् हरीणाम् वायव्यमादाय ततोपरास्त्रम् रामः प्रचिक्षेप निशाचराय समुद्गरम् तेन जहार बाहुम् सकृत्तबाहुस्तु मुलन्ननाद स तस्य बाहुर्गिरिशृङ्गकल्पः समुद्गरो राघव बाणकृत्तः पपात तस्मिन् हरिराजसैन्ये जघानताम् वानरवाहिनीम् च ते वानरा भग्नहतावशेषाः पर्यन्तमाश्रित्य तदा विषण्णाः प्रपीडिताङ्गाददृशुः सुघोरम् नरेन्द्ररक्षोऽधिपसन्निपातम् स कुम्भकर्णोऽस्त्रनिकृत्तबाहुर्महासि कृत्ताग्र इवाचलेन्द्रः उत्पाटयामास करेण वृक्षम् ततोऽभिदुद्रावरणे नरेन्द्रम् तन्तस्य बाहुम् सहतालवृक्षम् समुद्यतम् पन्नगभोगकल्पम् ऐन्द्रास्त्रयुक्तेन जघान रामो बाणेन जाम्बूनदचित्रितेन स कुम्भकर्णस्य भुजो निकृत्तः पपात भूमौ गिरिसन्निकाशः विचेष्टमानो निजघान वृक्षान् शैलाञ्छिलावानरराक्षसांश्च तम् छिन्नबाहुम् समवेक्ष्य रामः समापतन्तम् सहसा नदन्तम् द्वावर्धचन्द्रौ निशितौ प्रगृह्य चिच्छेदपादौ युधि राक्षसस्य तौ तस्य पादौ प्रदिशो दिशश्च गिरेर्गुहाश्चैव महार्णवम् च लङ्काम् च सेनाम् कपिराक्षसानाम् विनादयन्तौ विनिपेततुश्च निकृत्तबाहुर्विनिकृत्तपादो विदार्य वक्त्रम् बडवामुखाभम् दुद्रावरामम् सहसाभिगर्जन् राहुर्यथा चन्द्रमिवान्तरिक्षे अपूरयत्तस्य मुखम् शिताग्रैरामः शरैर्हेमपिनद्धपुङ्खैः सम्पूर्णवक्त्रो न शशाक वक्तुम् चुकूजकृच्छ्रेण मुमूर्छ चापि अथाददे सूर्यमरीचिकल्पम् सब्रह्मदण्डान्तककालकल्पम् अरिष्टमैन्द्रम् निशितम् सुपुङ्खम् रामः शरम् मारुततुल्यवेगम् तम् वज्रजाम्बूनदचारुपुङ्खम् प्रदीप्तसूर्यज्वलनप्रकाशम् महेन्द्रवज्राशनितुल्यवेगम् रामः प्रचिक्षेप निशाचराय ससायको राघव बाहुचोदितो दिशस्वभासा दश सम्प्रकाशयन् विधूमवैश्वानर भीमदर्शनो जगाम शक्राशनि भीमविक्रमः
स तन्महापर्वतकूटसन्निभम् सुवृत्तदंष्ट्रम् चलचारुकुण्डलम् चकर्तरक्षोऽधिपतेः शिरस्तदा यथैव वृत्रस्य पुरा पुरन्दरः कुम्भकर्णशिरो भाति कुण्डलालङ्कृतम् महत् आदित्येऽभ्युदिते रात्रौ मध्यस्थ इव चन्द्रमाः तद्रामबाणाभिहतम् पपात रक्षः शिरः पर्वतसन्निकाशम् बभञ्जचर्या गृहगोपुराणि प्राकारमुच्चम् तमपातयच्च तच्चातिकायम् हिमवत्प्रकाशम् रक्षस्तदातोयनिधौ पपात ग्राहान् परान् मीनवरान् भुजङ्गमान् ममर्दभूमिम् च तथा विवेश तस्मिन्हते ब्राह्मणदेवशत्रौ महाबले संयति कुम्भकर्णे चचालभूर्भूमिधराश्च सर्वे हर्षाच्च देवास्तु मुलम् प्रणेदुः ततस्तु देवर्षिमहर्षिपन्नगाः सुराश्च भूतानि सुपर्णगुह्यकाः स यक्षगन्धर्वगणानभोगताः प्रहर्षिता रामपराक्रमेण ततस्तु ते तस्य वधेन भूरिणा मनस्विनो नैरृतराजबान्धवाः विनेदुरुच्चैर्व्यथिता रघूत्तमम् हरिम् समीक्ष्यैव यथा मतङ्गजाः स देवलोकस्य तमो निहत्य सूर्यो यथा राहुमुखाद्विमुक्तः तथा व्यभासीद्धरिसैन्यमध्ये निहत्य रामो युधि कुम्भकर्णम् प्रहर्षमीयुर्बहवश्च वानराः प्रबुद्धपद्मप्रतिमैरिवाननैः अपूजयन् राघवमिष्टभागिनम् हतेरिपौ भीमबले नृपात्मजम् स कुम्भकर्णम् सुरसैन्यमर्दनम् महत्सु युद्धेषु कदा जनाजितम् ननन्द हत्वा भरताग्रजोरणे महासुरम् वृत्रमिवामराधिपः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 67तमः सर्गः।